जय श्री कुल देवता। यदि जीवन में भय, रोग, शत्रु बाधा या अचानक संकट घेर रहे हों तो यह बजरंग रक्षा कवच के 11 पाठ श्रद्धा से सुने। महावीर हनुमान की यह प्राचीन स्तुति मन को स्थिर करती है और भीतर साहस जागृत करती है। श्री बजरंग रक्षा कवचम। वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरंगं नमाम्यहम्। अंजनी गर्भसंभूतं वायुपुत्रं महाबलं सर्वसंकटहर्तारं बजरंगं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्मसुधारकः शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तो कालत्रयविरोचिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अंजनी गर्भसंभूतं वायुपुत्रं महाबलं सर्वसंकटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्मसुधारकः शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तो कालत्रयविरोचिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय। हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनी गर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्मसुधारकः। शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तो कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके। सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत्। तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनी गर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्मसुधारकः। शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तो कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके। सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत्। तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनी गर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं। बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्मसुधारकः। शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तु कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके। सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत्। तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं। सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्मसुधारकः। शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तु कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके। सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत्। तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं। सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्म सुधारकः। शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तो कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्म सुधारकः। शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तो कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्म सुधारकः। शत्रुच्छेदन कालेषु हनुमान में सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तु कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके। सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत्। तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनी गर्भसम्भूतं वायुपुत्रं महाबलं। सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्म सुधारकः। शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तु कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके। सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत्। तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधत्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनी गर्भसम्भूतं वायुपुत्रं महाबलं। सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायकः। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावनः। मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायकः। उरस्थले महावीरः सर्वभीतिनिवारणः। बाहु मे पातु तेजस्वी करौ कर्म सुधारकः। शत्रुच्छेदनकालेषु हनुमान् मे सहायकः। कट्यां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तो कालत्रयविरोचिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्वितः। एतत् कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते। श्री बजरंग रक्षा कवचम श्री बजरंग देवार्पणमस्तु।